सुभाषितं संस्कृतं कक्षायाः अनुभवकथनं। सुभाषितं संस्कृतं कक्षाः संस्कृतभारतस्य सहायेन सञ्चालितः आसन्। कक्षाः उत्तमरीत्या सम्पादितः आसन्। प्रत्येकं सुभाषितं नैतिकमूल्यानि उदाहरणैः सह उपदिशति। नन्दकुमारः विश्वजित् महोदयौ कक्षां रोचकं कृतवन्तौ। ते प्रेरकव्याख्यानानि दत्तवन्तः। सन्धिः, समासः, कालः, लिङ्गः च सरलतया शिक्षितुं सम्भवम् आसीत्। संवादैः, अभ्यासैः, प्रश्नमञ्जूषया, संशयनिवारणसत्रैश्च संस्कृताध्ययनं सुलभं क्रियते। परोपकारः, प्रियवाचकः, परहितः, विद्यायाः महत्त्वं, सन्तः स्वभावः इति विषये अहं ज्ञातवान्। मम केचन प्रियतमानि सुभाषितानि सन्ति। सदयं हृदयं यस्य भाषितं सत्यभूषितं, कायः परहिते यस्य कलिस्तस्य करोति किम्। नाहं जानामि केयूरे, नाहं जानामि कुण्डले, नूपुरे त्वभिजानामि नित्यं पादाभिवन्दनात्। विना वेदं विना गीतां, विना रामायणीं कथां, विना कविं कालिदासं, भारतं भारतं नहि। अतः मम कक्षायां सर्वथा सुखदः अनुभवः आसीत्।